ॐ देवी कूष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारुचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीङ्कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारुचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीङ्कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदाधनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदाधनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदाधनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदाधनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदाधनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां। प्रफुल्लवन्दनां चारुचिबुकां कान्तकपोलां तुगमकुचां। कोमलाङ्गी स्मेरमुखी श्रीङ्कटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं। चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं। परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसरकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां। प्रफुल्लवन्दनां चारुचिबुकां कान्तकपोलां तुगमकुचां। कोमलाङ्गी स्मेरमुखी श्रीङ्कटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं। चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं। परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसरकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारोचिबुकां कान्तकपोलां तुगमकुचां कोमलाङ्गी स्मेरमुखी श्रीं कटिं निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा कूष्माण्डे प्रणमाम्यहं जगतमाता जगतकर्त्री जगदाधाररूपणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसरकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलशचक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलमण्डितां। प्रफुल्लवन्दनां चारुचिबुकां कान्तकपोलां तुगमकुचां। कोमलाङ्गी स्मेरमुखी श्रीङ्कटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगतमाता जगतकर्त्री जगदाधाररूपणीं। चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं। परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसरकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु।